अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रभृति इस्राएल देशस्य द्विदिवसीयां यात्रां करोति। इस्राएल देशस्य प्रधानमन्त्रिणा बेंजामिन नेतन्याहू इत्येतेन समं मेलनं समाचर्य क्षेत्रीयेषु वैश्विकप्रकरणेषु करिष्यति विचारम्। तावत् इस्राएल देशस्य संसदपि सम्बोधयेत् प्रधानमन्त्री नरेन्द्र मोदी। प्रधानमन्त्रिणः मोदिनः यात्रायाः प्राक् देशद्वयेन पुनरुदीरिता आतङ्कवादविरोधे जीरो टॉलरेंस इत्येषा नीतिः। भारत इस्राएल संयुक्त कार्यसमूहस्य उपवेशने सीमापारातङ्कवादस्य कृता निन्दा। तावत् संयुक्तराष्ट्रे FATF इत्यत्र वित्तीय कार्याचरण कार्यबले सहयोग समेधनमुद्दिश्य प्रकटितं गता सहमतिः। पश्चिमबंगाले SIR इत्यत्र विशेष गहन परीक्षण प्रक्रियायां संघर्षः अस्ति जायमानः। भारतीय जनता पार्टी इत्येतेन दलेन प्रक्रियया विलम्बार्थं मुख्यमन्त्रिपदासीना ममता बनर्जी इत्येषा अलक्षिता। राज्य प्रशासनस्य अथ निर्वाचनायोगस्य मन्त्रणायाः प्राक् मुख्य सचिवस्य मनोज पंत इत्येतस्य उपस्थितौ प्रकाशिता रुष्टता। तावत् विधिपरस्य कार्याचरणस्य अपि अस्ति अभियाचना। ब्राजील देशे प्रचण्ड वृष्ट्या जनजीवनं जायमानं दुष्प्रभावितम्। 25 जनानां तत्र मृत्युः, 43 जनाः विलुप्ताः। जलौघेन भूस्खलनकारणेन च विद्यालयाः पिनद्धाः। तावत् 400 जनाः विस्थापितं गताः। अपि च इंग्लैंड दलं संवृत्तं T20 क्रिकेट विश्वकप इत्येतस्याः प्रतियोगितायाः उपान्त्यचक्रे प्रवेशप्राप्तवत् प्रथमं वृन्दम्। प्रतियोगिताक्रमे अद्य श्रीलंका न्यूजीलैंड मध्ये भवेत् साम्मुख्यम्। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रभृति इस्राएल देशस्य द्विदिवसीयां यात्रां करोति। अत्रान्तरे प्रधानमन्त्री मोदी इस्राएल देशस्य प्रधानमन्त्रिणा बेंजामिन नेतन्याहू इत्येतेन समं द्विपक्षीयं मेलनं कुर्यात्। प्रधानमन्त्रिणः एषा यात्रा इस्राएल देशस्य प्रधानमन्त्रिणः बेंजामिन नेतन्याहू इत्येतस्य निमन्त्रणे जायमाना अस्ति। अवधेयं यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः इस्राएल देशस्य तदीय समकक्षेण समं समाचरिते द्विपक्षीय सहयोगे सविस्तरं चर्चा भविष्यति। अत्र विज्ञान प्रौद्योगिकी नवाचार रक्षा सुरक्षा कृषि जलप्रबन्धनादीनि क्षेत्राणि सम्मिलितानि सन्ति। तावत् इस्राएल देशस्य संसदपि सम्बोधयेत् प्रधानमन्त्री नरेन्द्र मोदी इत्यवधेयम्। तावत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः इस्राएल यात्रायाः पूर्वम् एकः अन्यः अपि उपक्रमः स्वीकृतं गतः। द्वयोः देशयोः मुक्तव्यापारसन्धौ प्रथमचक्रस्तरीया वार्ता सोमवासरे दिल्ल्याम् आरब्धा, या प्रायः 4 दिनानि यावत् निरन्तरं भवेत्। केन्द्रीय वाणिज्योद्योगमन्त्री पीयूष गोयलः मंगलवासरे भारतम् आयातम् इस्राएल देशीयं प्रतिनिधिमण्डलं मिलितवान्। इदं प्रतिनिधिमण्डलम् एतद्वर्षे फेब्रुवरी मासस्य 23 दिनाङ्कतः 26 दिनाङ्कं यावत् आयोजितायाः भारत इस्राएल मुक्त व्यापार सन्धिवार्तायाः प्रथमचरणे भागं ग्रहीतुं भारतं प्राप्तम् अस्ति। केन्द्रीय मन्त्री पीयूष गोयलः उक्तवान् यत् भारत इस्राएल मुक्त व्यापार सन्धिवार्ता उभयोः देशयोः मध्ये द्विपक्षीय व्यापारम् आर्थिक सहयोगं च भृशं सुदृढं कर्तुं महत्वपूर्णसोपानत्वेन अस्ति। सः विश्वासं प्रकटितवान् यत् एषः सन्धिः उभयदेशयोः व्यावसायिकानां नागरिकाणां च कृते नूतनान् अवसरान् सृजेत्, परस्परम् आर्थिकसम्बन्धान् च अतोपि विस्तारं दद्यात्। तत्रैव प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे केन्द्रीय मन्त्रिमण्डलस्य उपवेशनं गतदिने अभवत्। विशिष्टं हि एतत् प्रधानमन्त्रिणः नूतने सेवातीर्थ इत्याख्ये कार्यालये प्रथमवारम् एतद् उपवेशनं सम्पन्नम्। एतस्मिन् उपवेशने सेवा संकल्प प्रस्तावः स्वीकृतं गतः। केन्द्रीय मन्त्रिमण्डलस्य उपवेशनस्य अनन्तरं केन्द्रीय मन्त्री अश्विनी वैष्णवः उपवेशनगतान् निर्णयान् विज्ञापितवान्। असौ सूचितवान् यत् वयं तादृशस्य भारतस्य स्वप्नं दृष्टवन्तः यस्य चिन्तनं स्वदेशी संकल्पः आत्मनिर्भरतायुतः
दिशा च सेवा कर्तव्य समर्पणभावैः प्रेरिताः भवेयुः। सेवातीर्थ इत्येतत् केवलं प्राशासनिकं परिसरमात्रं नास्ति, एतत्तु राष्ट्रसेवायाः पवित्रकेन्द्रमस्ति इति। आज सेवा तीर्थ में प्रथम कैबिनेट बैठक हुई। इसमें सेवा संकल्प प्रस्ताव, जो कि भारत की विकास यात्रा में एक नया आरंभ है, ये प्रस्ताव यहाँ पर आज कैबिनेट में रिजॉल्व किया गया, स्वीकार किया गया। माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी की अध्यक्षता में नए प्रधानमंत्री कार्यालय सेवा तीर्थ में केंद्रीय मंत्रिमंडल की ऐतिहासिक प्रथम बैठक आयोजित हो रही है। यह बैठक एवं यह भवन नए भारत के नवनिर्माण की एक प्रत्यक्ष अभिव्यक्ति है। इस शुभारंभ के साथ ही हम उस भविष्य का स्वागत कर रहे हैं जिसके निर्माण में सदियों का श्रम लगा है। केन्द्रीय मंत्रिमंडलीय उपवेशने केरलराज्यस्य नाम परिवर्तनपरा स्वीकृतिः अपि अभवत्। केरलस्य नाम परिवर्त्य अधुना केरलम् इत्येतत् स्यात्। नाम परिवर्तन संबद्धं विधेयकं संसदि उपस्थापयितुम् अधुना राष्ट्रपतेः अनुशंसनं प्रशासनम् आप्नुयात्। भाषा के आधार पर राज्यों के डिलिमिटेशन हुए, राज्यों का निर्माण हुआ, तब से एक बड़ी डिमांड थी कि केरला का नाम केरलम होना चाहिए, जो कि मलयालम भाषा में केरलम कहा जाता है, इसलिए इसका नाम केरलम होना चाहिए। ये बड़े लंबे टाइम से डिमांड रही है। इस डिमांड को आज यूनियन कैबिनेट ने अप्रूवल दिया। तत्रैव केन्द्रीय मंत्री अश्विनी वैष्णवः एतदपि विज्ञापितवान् यत् प्रधानमंत्री निर्धन कल्याणान्न योजनायाः अन्तर्गतं 80 कोटि नागरिकान् यावत् खाद्यान्नं प्रापय्य दुर्भिक्षा स्थितिः समापिता अस्ति। प्रधानमंत्री गरीब कल्याण अन्न योजना के तहत करीब 80 करोड़ नागरिकों तक खाद्य सुरक्षा पहुंचाकर भुखमरी के अभिशाप का अंत किया गया है। स्वच्छ भारत मिशन के अंतर्गत 12 करोड़ से अधिक शौचालयों के निर्माण से करोड़ों परिवारों और महिलाओं को गरिमापूर्ण जीवन मिला है। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः सम्प्रति राज्यत्रयस्य चतुर्दिवसीय यात्रायां वर्तते। यात्रायाः द्वितीये दिने अर्थात् अद्य राष्ट्रपतिः महाराष्ट्रस्य शेगांव नागपुरयोः स्थास्यति। शेगांव तत्र 26,200 चतुर्दिवसीयं राष्ट्रियारोग्यमेलकं प्रवर्तिष्यते। अत्र आयुर्वेद, योग, प्राकृतिकचिकित्सा, यूनानी, सिद्ध, सोवा, रिक्पा, होमियोपैथी संगमः भविष्यति। राष्ट्रपतिवर्या अस्य मेलकस्य उद्घाटनं करिष्यति इत्यवधेयम्। उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः नवदिल्ल्याम् ऐषमः टूरिज्म लीडरशिप समिट इत्येतस्य सम्मेलनस्य उद्घाटनं कृतवान्। एतस्य आयोजनं यूएस इंडिया स्ट्रैटेजिक पार्टनरशिप फोरम इत्येतेन मञ्चेन इनक्रेडिबल इंडिया संकला फाउंडेशन इत्येताभ्यां प्रकल्पाभ्यां सह मिलित्वा कृतम्। सम्मेलनावधौ केन्द्रीय पर्यटन संस्कृति मंत्री गजेन्द्र सिंह शेखावतः अपि उपस्थितः आसीत्। उपराष्ट्रपतिः अत्रावसरे कथितवान् यत् पर्यटनम् उद्योगमात्रं नैव अपितु संस्कृतीनां मिथः सेतुरूपम् अस्ति। असौ कथितवान् यत् भारते यूनेस्को संस्थासूचीगतानां विश्वरिक्तस्थलानां संरक्षणकार्ये अथ विश्वस्तरीय विकासे च विशेषावधानस्य आवश्यकता अस्ति इति। With its civilizational heritage, diverse landscapes, spiritual traditions and youthful demographic dividend, India is poised to redefine tourism for the world. From heritage circuits and ecotourism initiatives to digital tourism platforms and sustainable hospitality models, innovation is reshaping the sector at an extraordinary pace. As we strengthen our tourism infrastructure across the country, special focus must also be given to the preservation and world-class development of our UNESCO World Heritage sites, which represent India's civilizational depth and cultural leadership.
केन्द्रीयः गृहमन्त्री अमितशाहः अद्य प्रभृति बिहारराज्यस्य सीमावर्ति क्षेत्राणां त्रिदिवसीययात्रायां वर्तते। अस्याः यात्रायाः मुख्यमुद्देश्यं सीमासुरक्षायाः, अवैधप्रवेशस्य, सीमाञ्चलक्षेत्रे जनसाङ्ख्यिकीयपरिवर्तनस्य च समीक्षणम् अस्ति। सः अररिया, किशनगंज, पूर्णियायाः समेत्य 7 सीमावर्तिजनपदानां जनपदाधिकारिभिः, रक्ष्यधीक्षकैः, अन्यैः च वरिष्ठाधिकारिभिः सह उपवेशनं करिष्यति। तत्रैव पश्चिमबंगाले SIR इत्यत्र विशेषगहनपरीक्षणप्रक्रियायां संघर्षः जायमानः अस्ति। भारतीय जनता पार्टी इत्येतेन दलेन प्रक्रियायां विलम्बार्थं मुख्यमन्त्रिपदासीना ममता बैनर्जी इत्येषा आलक्षिता अस्ति। तत्रैव राज्यप्रशासनस्य अथ निर्वाचनायोगस्य मन्त्रणायाः प्राक् मुख्यसचिवस्य मनोज पन्तस्य उपस्थितौ अपि तत्र रुष्टता प्रकाशितं गता। तावत् विधिपरस्य कार्याचरणस्य अपि तत्र अभियाचना अस्ति। पश्चिमबंगाले SIR इत्यत्र विशेषगहनपरीक्षणप्रक्रियायां 60 लक्षाधिकानाम् आवेदनानां कार्यपरं समाह्वानं कृतं गतम् अस्ति। यथासमयं वादश्रवणं समाचरितुं सहस्रसंख्याकानां न्यायाधीशानां तत्र आवश्यकता अस्ति इत्यपि प्रतिपादितं गतम्। उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः सिंगापुर यात्रावधौ GIC इत्येतस्य सिंगापुर प्रशासन निवेश निगमस्य मुख्य कार्यपालकाधिकारिणा लिम चौकियाट इत्यमुना समं मेलनं कृतवान्। प्रतिनिधिमण्डल संवलिते एतस्मिन् उपवेशने मुख्यमन्त्री योगी आदित्यनाथः उत्तरप्रदेशाय सिंगापुर प्रशासन निवेश निगमेन विहितायाः सहभागितायाः प्रशंसां कृतवान्। एतेन सममेव उपवेशने गंगा एक्सप्रेसवे इत्याख्यायां परियोजनायां IRB इत्येतस्य सहयोगे अथ ग्रीनको इत्यस्य साहाय्येन साकं राज्ये जायमानेषु विकासकार्येषु अपि चर्चा जाता। केन्द्रीय कृष्णागार खनन मंत्री G किशन रेड्डी इत्यसौ भाभा इत्येतस्य परमाणु अनुसंधान केन्द्रस्य वैज्ञानिकैः सह NLC इंडिया लिमिटेड इत्येतस्य अधिकारिभिः समं विविधेषु विषयेषु चर्चां कृतवान्। तावत् एतस्मिन् उपवेशने मुख्यरूपेण विद्युत् संयन्त्रेभ्यः उत्पन्नात् फ्लाई ऐश इत्येतस्मात् भस्मात् दुर्लभार्थ खनिजस्य निष्कर्षण संवर्धने बलं प्रदत्तं गतम्। एतादृशः अयम् उपक्रमः भारतस्य खनिज पारिस्थितिकीति तन्त्रस्य प्रबलीकरणदिशि महत्वपूर्णः कथ्यते। गल्फ इत्येतस्याः खाति सहयोग परिषदः महासचिवः जासिम मोहम्मद अल बुदाइबी इत्येषः नवदिल्लीं सम्प्राप्तवान्। अत्रावधौ विदेशमन्त्रालयस्य प्रवक्ता रणधीर जायसवालः एतस्याः गल्फ सहयोग परिषदः महासचिवस्य आगमने प्रोक्तवान् यत् GCC इत्येतस्य महासचिवस्य एषा यात्रा ऐतिहासिकी अस्ति, या हि खलु भारत गल्फ सहयोग परिषदः मध्ये प्रवर्तमानान् सुदृढसम्बन्धान् इतोपि दृढां करिष्यति। दक्षिणपूर्ववर्ती ब्राजील देशे निरन्तरं जायमान प्रचण्डवृष्टिभिः व्यापकविनाशः विधीयते। जुइस डी फोरा इति नगरे भूस्खलने न्यूनातिन्यूनम् 18 जनाः मृताः। तत्रैव दक्षिणपूर्वदिशि मिनस गेरायस इत्यत्र वर्षासम्बद्धघटनासु प्रायः 25 जनानां मृत्योः पुष्टिः अभवत्। अथापि 43 जनाः लुप्ताः इति सूचना आयाति। उबा इत्यत्र अपि 7 जनाः प्राणान् त्यक्तवन्तः। नगरपालिका प्रशासनस्य अनुसारं जुइस डी फोरा इत्यत्र प्रायः 44,400 जनाः विस्थापितं गताः। अनेकेषु नगरपालिका विद्यालयेषु जलप्लावनस्य, भूस्खलनस्य च कारणेन कक्षाः स्थगिताः सन्ति। विगत दिवसैः पंजाब राज्यस्य राज्यपालः गुलाब चंद कटारिया होशियारपुरस्य यात्रायामस्ति। एतत् क्रमे असौ तत्र स्थितं शोधकार्याय प्रसिद्धं पंजाब विश्वविद्यालयीयं विश्वेश्वरानन्द विश्वबन्धु संस्कृत भारती अनुशीलन संस्थानं गतवान्। एतस्मिन् विशिष्टावसरे चण्डीगढे स्थितस्य पंजाब विश्वविद्यालयस्य कुलपतिपदासीना प्रोफेसर रेणु विग इत्येषा अपि उपस्थिता अभवत्। एतस्मिन् कार्यक्रमे कार्यक्रमाधिकारित्वेन स्थिता प्रोफेसर ऋतुबाला संस्थानस्य संघर्षपूर्णं समृद्धम् इतिहासं, ज्ञानपरम्परां, ज्ञाननिधिम्, उपलब्धीन्, भावियोजनाः च राज्यपालवर्यस्य कुलपतेः च समक्षम् उपस्थापितवती। अत्र कार्यक्रमे राष्ट्रपति पुरस्कारेण सम्मानितस्य आचार्य इन्द्रदत्त उनियालस्य अभिनन्दन ग्रन्थस्य लोकार्पणम् अभवत्।
अस्मिन् विशेषावसरे राज्यपालः कुलपतिश्च संस्थाने संकलितानां पाण्डुलिपीनाम् अवलोकनं प्रकृत्य विभागीय पुस्तकालये छात्रैः संवादं कृतवन्तौ। एतस्मिन् क्रमे गुलाबचंद कटारिया संस्थाने स्थितं संग्रहालयं पुस्तकालये स्थापिते सुरक्षितज्ञाननिधेः रक्षणविषये चर्चितवान्। सहैव संस्थाने विकासाय पूर्णं सहयोगं दातुम् असौ आश्वासनं प्रदत्तवान्। एतेन सहैव एतद् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।